नमः। ॐ नमस्ते गणपतये त्वं एव प्रत्यक्षं तत्त्वमसि त्वं एव केवलं कर्तासि त्वं एव केवलं कर्तासि त्वं एव केवलं कर्तासि त्वं एव सर्वं कलितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा। ॐ मृतं वदस्मि ॐ सत्यं वदस्मि स्वाहा। अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानो नमः। ॐ नमस्ते गणपतये त्वं एव प्रत्यक्षं तत्त्वमसि त्वं एव केवलं कर्तासि त्वं एव केवलं कर्तासि त्वं एव केवलं कर्तासि त्वं एव सर्वं कलितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं